श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। समत्तको यष्टिभकान्। समस्तको यष्टिभकान्। पादपान् पुष्पशालिनः। पादपान् पुष्पशालिनः। समत्तको यष्टिभकान्। समस्तको यष्टिभकान्। पादपान् पुष्पशालिनः। पादपान् पुष्पशालिनः। उद्वहन् ऊरुवेगेन। उद्वहन् ऊरुवेगेन। जगाम विमलेम्बरे। जगाम विमलेम्बरे। उद्वहन् ऊरुवेगेन। उद्वहन् ऊरुवेगेन। जगाम विमलेम्बरे। जगाम विमलेम्बरे। समत्तको यष्टिभकान् पादपान् पुष्पशालिनः। उद्वहन् ऊरुवेगेन जगाम विमलेम्बरे। ऊरुवेगोद्धता वृक्ष। ऊरुवेगोद्धता वृक्ष। मुहूर्तं कपिमन्वयुः। मुहूर्तं कपिमन्वयुः। ऊरुवेगोद्धता वृक्ष। ऊरुवेगोद्धता वृक्ष। मुहूर्तं कपिमन्वयुः। मुहूर्तं कपिमन्वयुः। प्रस्थितं दीर्घमध्वानं। प्रस्थितं दीर्घमध्वानं। स्वबन्धुमिव बान्धवाः। स्वबन्धुमिव बान्धवाः। प्रस्थितं दीर्घमध्वानं। प्रस्थितं दीर्घमध्वानं। स्वबन्धुमिव बान्धवाः। स्वबन्धुमिव बान्धवाः। ऊरुवेगोद्धता वृक्ष मुहूर्तं कपिमन्वयुः। प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः। तदूरुवेगोन्मथिताः। तदूरुवेगोन्मथिताः। सालाश्चान्ये नगोत्तमाः। सालाश्चान्ये नगोत्तमाः। तदूरुवेगोन्मथिताः। तदूरुवेगोन्मथिताः। सालाश्चान्ये नगोत्तमाः। सालाश्चान्ये नगोत्तमाः। अनुजग्मुर्हनूमन्तम्। अनुजग्मुर्हनूमन्तम्। सैन्या इव महीपतिम्। सैन्या इव महीपतिम्। अनुजग्मुर्हनूमन्तम्। अनुजग्मुर्हनूमन्तम्। सैन्या इव महीपतिम्। सैन्या इव महीपतिम्। तदूरुवेगोन्मथिताः शालाश्चान्ये नगोत्तमाः। अनुजग्मुर्हनूमन्तम् सैन्या इव महीपतिम्। सुपुष्पिताग्रै बहुभिः। सुपुष्पिताग्रै बहुभिः। पादपैरन्वितः कपिः। पादपैरन्वितः कपिः। सुपुष्पिताग्रैर्बहुभिः। सुपुष्पिताग्रैर्बहुभिः। पादपैरन्वितः कपिः। पादपैरन्वितः कपिः। हनूमान् पर्वताकारो। हनूमान् पर्वताकारो। बभूवाद्भुतदर्शनः। बभूवाद्भुतदर्शनः। हनूमान् पर्वताकारो। हनूमान् पर्वताकारो। बभूवाद्भुतदर्शनः। बभूवाद्भुतदर्शनः। सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः। हनूमान् पर्वताकारो बभूवाद्भुतदर्शनः। सारवन्थोतये वृक्ष। सारवन्थोतये वृक्ष। न्यमज्जन् लवणाम्भसि। न्यमज्जन् लवणाम्भसि। सारवन्तोथये वृक्ष। सारवन्तोतये वृक्ष। न्यमज्जन् लवणाम्भसि। न्यमज्जन् लवणाम्भसि। भयादिव महेन्द्रस्य। भयादिव महेन्द्रस्य। पर्वता वरुणालये। पर्वता वरुणालये। भयादिव महेन्द्रस्य। भयादिव महेन्द्रस्य। पर्वता वरुणालये। पर्वता वरुणालये। सारवन्तोतये वृक्ष न्यमज्जन् लवणाम्भसि। भयादिव महेन्द्रस्य पर्वता वरुणालये। स नानाकुशलसम्पन्नः। कुसुमैकीर्णः स नानाकुसुमैकीर्णः कपिः साङ्कुरकोरकैः कपिः साङ्कुरकोरकैः स नानाकुसुमैकीर्णः स नानाकुसुमैकीर्णः कपिः साङ्कुरकोरकैः कपिः साङ्कुरकोरकैः शुशुभे मेघसङ्काशः शुशुभे मेघसङ्काशः खद्योतैरिव पर्वतः खद्योतैरिव पर्वतः शुशुभे मेघसङ्काशः शुशुभे मेघसङ्काशः खद्योतैरिव पर्वतः खद्योतैरिव पर्वतः स नानाकुसुमैकीर्णः कपिः साङ्कुरकोरकैः शुशुभे मेघसङ्काशः खद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः मुक्त्वा पुष्पाणि ते द्रुमाः विमुक्तास्तस्य वेगेन विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः मुक्त्वा पुष्पाणि ते द्रुमाः अवशीर्यन्त सलिले अवशीर्यन्त सलिले निवृत्ता सुहृदो यथा निवृत्ता सुहृदो यथा अवशीर्यन्त सलिले अवशीर्यन्त सलिले निवृत्ता सुहृदो यथा निवृत्ता सुहृदो यथा विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः अवशीर्यन्त सलिले निवृत्ता सुहृदो यथा लघुत्वेनोपपन्नं तद् लघुत्वेनोपपन्नं तद् विचित्रं सागरे पतत् विचित्रं सागरे पतत् लघुत्वेनोपपन्नं तद् लघुत्वेनोपपन्नं तद् विचित्रं सागरे पतत् विचित्रं सागरे पतत् द्रुमाणां विविधं पुष्पं द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं कपिवायुसमीरितं द्रुमाणां विविधं पुष्पं द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं कपिवायुसमीरितं लघुत्वेनोपपन्नं तद् विचित्रं सागरे पतत् द्रुमाणां विविधं पुष्पं कपिवायुसमीरितम् पुष्पौघेनानुविद्धेन पुष्पौघेनानुविद्धेन नानावर्णेन वानरः नानावर्णेन वानरः पुष्पौघेनानुविद्धेन पुष्पौघेनानुविद्धेन नानावर्णेन वानरः नानावर्णेन वानरः बभौ मेघ इवोद्यन्वै बभौ मेघ इवोद्यन्वै विद्युद्गणविभूषितः विद्युद्गणविभूषितः बभौ मेघ इवोद्यन्वै बभौ मेघ इवोद्यन्वै विद्युद्गणविभूषितः विद्युद्गणविभूषितः पुष्पौघेनानुविद्धेन नानावर्णेन वानरः बभौ मेघ इवोद्यन्वै विद्युद्गणविभूषितः तस्य मेघसमाधूतैः तस्य मेघसमाधूतैः पुष्पैस्तोयम् अदृश्यत पुष्पैस्तोयम् अदृश्यत तस्य मेघसमाधूतैः तस्य मेघसमाधूतैः पुष्पैस्तोयम् अदृश्यत पुष्पैस्तोयम् अदृश्यत ताराभिरभिरामाभिः ताराभिरभिरामाभिः उदिताभिरिवाम्बरम् उदिताभिरिवाम्बरम् ताराभिरभिरामाभिः ताराभिरभिरामाभिः उदिताभिरिवाम्बरम् उदिताभिरिवाम्बरम् तस्य वेगसमाधूतैः पुष्पैस्तोयमदृश्यत ताराभिरभिरामाभिः उदिताभिरिवाम्बरम् तस्याम्बरगतौ बाहू तस्याम्बरगतौ बाहू ददृशा ते प्रसारितौ ददृशा ते प्रसारितौ। तस्याम्बरगतौ बाहू। तस्याम्बरगतौ बाहू। ददृशाते प्रसारितौ। ददृशाते प्रसारितौ। पर्वताग्राद्विनिष्क्रान्तौ। पर्वताग्राद्विनिष्क्रान्तौ। पञ्चास्यामिव पन्नगौ। पञ्चास्यामिव पन्नगौ। पर्वताग्राद्विनिष्क्रान्तौ। पर्वताग्राद्विनिष्क्रान्तौ। पञ्चास्यामिव पन्नगौ। पञ्चास्यामिव पन्नगौ। तस्याम्बरगतौ बाहू। ददृशाते प्रसारितौ। पर्वताग्राद्विनिष्क्रान्तौ। पञ्चास्यामिव पन्नगौ। पिबन्निव भवौ श्रीमान्। पिबन्निव भवौ श्रीमान्। सोर्मिमालं महार्णवम्। सोर्मिमालं महार्णवम्। पिबन्निव भवौ श्रीमान्। पिबन्निव भवौ श्रीमान्। सोर्मिमालं महार्णवम्। सोर्मिमालं महार्णवम्। पिपासूरिव चाकाशम्। पिपासूरिव चाकाशम्। ददृशे स महाकपिः। ददृशे स महाकपिः। पिपासुरिव चाकाशम्। पिपासुरिव चाकाशम्। ददृशे स महाकपिः। ददृशे स महाकपिः। पिबन्निव भवौ श्रीमान्। सोर्मिमालं महार्णवम्। पिपासुरिव चाकाशम्। ददृशे स महाकपिः। पिपासुरिव चाकाशम्। पिपासुरिव चाकाशम्। ददृशे स महाकपिः। ददृशे स महाकपिः। तस्य विद्युत्प्रभाकारे। तस्य विद्युत्प्रभाकारे। वायुमार्गानुसारिणः। वायुमार्गानुसारिणः। तस्य विद्युत्प्रभाकारे। तस्य विद्युत्प्रभाकारे। वायुमार्गानुसारिणः। वायुमार्गानुसारिणः। नयने सम्प्रकाशेते। नयने सम्प्रकाशेते। पर्वतस्थाविवानलौ। पर्वतस्थाविवानलौ। नयने सम्प्रकाशेते। नयने सम्प्रकाशेते। पर्वतस्थाविवानलौ। पर्वतस्थाविवानलौ। तस्य विद्युत्प्रभाकारे। वायुमार्गानुसारिणः। नयने सम्प्रकाशेते। पर्वतस्थाविवानलौ। पिङ्गे पिङ्गाक्षमुख्यस्य। पिङ्गे पिङ्गाक्षमुख्यस्य। बृहति परिमण्डले। बृहति परिमण्डले। पिङ्गे पिङ्गाक्षमुख्यस्य। पिङ्गे पिङ्गाक्षमुख्यस्य। बृहति परिमण्डले। बृहति परिमण्डले। चक्षुषी सम्प्रकाशेते। चक्षुषी सम्प्रकाशेते। चन्द्रसूर्या विवोदितौ। चन्द्रसूर्या विवोदितौ। चक्षुषी सम्प्रकाशेते। चक्षुषी सम्प्रकाशेते। चन्द्रसूर्या विवोदितौ। चन्द्रसूर्या विवोदितौ। पिङ्गे पिङ्गाक्षमुख्यस्य। बृहति परिमण्डले। चक्षुषी सम्प्रकाशेते। चन्द्रसूर्या विवोदितौ। मुखं नासिकया तस्य। मुखं नासिकया तस्य। ताम्रया ताम्रमाबभौ। ताम्रया ताम्रमाबभौ। मुखं नासिकया तस्य। मुखं नासिकया तस्य। ताम्रया ताम्रमाबभौ। ताम्रया ताम्रमाबभौ। सन्ध्यया समभिस्पृष्टम्। सन्ध्यया समभिस्पृष्टम्। यथा सूर्यस्य मण्डलम्। यथा सूर्यस्य मण्डलम्। सन्ध्यया समभिस्पृष्टम्। सन्ध्यया समभिस्पृष्टम्। यथा सूर्यस्य मण्डलम्। यथा सूर्यस्य मण्डलम्। मुखं नासिकया तस्य। ताम्रया ताम्रमाबभौ। सन्ध्यया समभिस्पृष्टम्। यथा सूर्यस्य मण्डलम्। लाङ्गूलं च समाविद्धम्। लाङ्गूलं च समाविद्धम्। प्लवमानस्य शोभते। प्लवमानस्य शोभते। लाङ्गूलं च समाविद्धम्। लाङ्गूलं च समाविद्धम्। प्लवमानस्य शोभते। प्लवमानस्य शोभते। अम्बरे वायुपुत्रस्य। अम्बरे वायुपुत्रस्य। शक्रध्वज इवोच्छ्रितः। शक्रध्वज इवोच्छ्रितः। अम्बरे अम्बरे वायुपुत्रस्य। अम्बरे वायुपुत्रस्य। शक्रध्वज इवोच्छ्रितः। शक्रध्वज इवोच्छ्रितः। लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते। अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः। लाङ्गूलचक्रेण महान्। लाङ्गूलचक्रेण महान्। शुक्लदंष्ट्रो नीलात्मजः। शुक्लदंष्ट्रो नीलात्मजः। लाङ्गूलचक्रेण महान्। लाङ्गूलचक्रेण महान्। शुक्लदंष्ट्रो नीलात्मजः। शुक्लदंष्ट्रो नीलात्मजः। व्यरोचत महाप्राज्ञः। व्यरोचत महाप्राज्ञः। परिवेशीव भास्करः। परिवेशीव भास्करः। व्यरोचत महाप्राज्ञः। व्यरोचत महाप्राज्ञः। परिवेशीव भास्करः। परिवेशीव भास्करः। लाङ्गूलचक्रेण महान् शुक्लदंष्ट्रो नीलात्मजः। व्यरोचत महाप्राज्ञः परिवेशीव भास्करः। स्निग्धेशेनाभिताम्रेण। स्निग्धेशेनाभिताम्रेण। रराजसमहाकपिः। रराजसमहाकपिः। स्निग्धेशेनाभिताम्रेण। स्निग्धेशेनाभिताम्रेण। रराजसमहाकपिः। रराजसमहाकपिः। महता दारितेनेव। महता दारितेनेव। गिरिर्गैरिकधातुना। गिरिर्गैरिकधातुना। महता दारितेनेव। महता दारितेनेव। गिरिर्गैरिकधातुना। गिरिर्गैरिकधातुना। स्निग्धेशेनाभिताम्रेण रराजसमहाकपिः। महता दारितेनेव गिरिर्गैरिकधातुना। तस्य वानरसिंहस्य। तस्य वानरसिंहस्य। प्लवमानस्य सागरम्। प्लवमानस्य सागरम्। तस्य वानरसिंहस्य। तस्य वानरसिंहस्य। प्लवमानस्य सागरम्। प्लवमानस्य सागरम्। कक्षान्तरगतो वायुः। कक्षान्तरगतो वायुः। जीमूत इव गर्जति। जीमूत इव गर्जति। कक्षान्तरगतो वायुः। कक्षान्तरगतो वायुः। जीमूत इव गर्जति। जीमूत इव गर्जति। तस्य वानरसिंहस्य प्लवमानस्य सागरम्। कक्षान्तरगतो वायुः जीमूत इव गर्जति। खे यथा निपतन्त्युल्का। खे यथा निपतन्त्युल्का। ह्युत्तरान्ताद्विनिसृता। ह्युत्तरान्ताद्विनिसृता। खे यथा निपतन्त्युल्का। खे यथा निपतन्त्युल्का। ह्युत्तरान्ताद्विनिसृता। ह्युत्तरान्ताद्विनिसृता। दृश्यते सानुबन्धा च। दृश्यते सानुबन्धा च। तथा स कपिकुञ्जरः। तथा स कपिकुञ्जरः। दृश्यते सानुबन्धा च। दृश्यते सानुबन्धा च। तथा स कपिकुञ्जरः। तथा स कपिकुञ्जरः। के यथा निपतन्त्युल्का ह्युत्तरान्ताद्विनिसृता। दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः। पतत्पतङ्गसङ्काशो। पतत्पतङ्गसङ्काशो। व्यायतः शुशुभे कपिः। व्यायतः शुशुभे कपिः। पतत्पतङ्गसङ्काशो। पतत्पतङ्गसङ्काशो। व्यायतः शुशुभे कपिः। व्यायतः शुशुभे कपिः। प्रवृद्ध इव मातङ्गः। प्रवृद्ध इव मातङ्गः। कक्षया बध्यमानया। कक्षया बध्यमानया। प्रवृद्ध इव मातङ्गः। प्रवृद्ध इव मातङ्गः। कक्षया बध्यमानया। कक्षया बध्यमानया। पतत्पतङ्गसङ्काशो व्यायतः शुशुभे कपिः। प्रवृद्ध इव मातङ्गः कक्षया बध्यमानया। उपरिष्टा शरीरेण। उपरिष्टा शरीरेण। छायया चावगाढया। छायया चावगाढया। उपरिष्टा शरीरेण। उपरिष्टा शरीरेण। छावया चावगाढया। छायया चावगाढया। सागरे मारुताविष्टा। सागरे मारुताविष्टा। नौरिवासीत् तदा कपिः। नौरिवासीत् तदा कपिः। सागरे मारुताविष्टा। सागरे मारुताविष्टा। नौरिवासीत् तदा कपिः। नौरिवासीत् तदा कपिः। उपरिष्टा शरीरेण छायया चावगाढया। सागरे मारुताविष्टा नौरिवासीत् तदा कपिः। यं यं देशं समुद्रस्य। यं यं देशं समुद्रस्य। जगाम स महाकपिः। जगाम स महाकपिः। यं यं देशं समुद्रस्य। यं यं देशं समुद्रस्य। जगाम स महाकपिः। जगाम स महाकपिः। सा तस्योरुवेगेन। सा तस्योरुवेगेन। सोन्माद इव लक्ष्यते। सोन्माद इव लक्ष्यते। सा तस्योरुवेगेन। सा तस्योरुवेगेन। सोन्माद इव लक्ष्यते। सोन्माद इव लक्ष्यते। स समुद्रस्य जगाम स महाकपिः। स तस्योरुवेगेन सोन्माद इव लक्ष्यते। सागरस्योर्मिमालानां। सागरस्योर्मिमालानां। उरसा शैलवर्ष्मणा। उरसा शैलवर्ष्मणा। सागरस्योर्मिमालानां। सागरस्योर्मिमालानां। उरसा शैलवर्ष्मणा। उरसा शैलवर्ष्मणा। अभिघ्नंस्तु महावेगः। अभिघ्नंस्तु महावेगः। पुप्लुवे स महाकपिः। पुप्लुवे स महाकपिः। अभिघ्नंस्तु महावेगः। अभिघ्नंस्तु महावेगः। पुप्लुवे स महाकपिः। पुप्लुवे स महाकपिः। सागरस्योर्मिमालानां उरसा शैलवर्ष्मणा। अभिघ्नंस्तु महावेगः पुप्लुवे स महाकपिः। कपिवातश्च बलवान्। कपिवातश्च बलवान्। मेघवातश्च निःसृतः। मेघवातश्च निःसृतः। कपिवातश्च बलवान्। कपिवातश्च बलवान्। मेघवातश्च निःसृतः। मेघवातश्च निःसृतः। सागरं भीमनिर्घोषं। सागरं भीमनिर्घोषं। कम्पयामास तुर्भृशं। कम्पयामास तुर्भृशं। सागरं भीमनिर्घोषं। सागरं भीमनिर्घोषं। कम्पयामास तुर्भृशं। कम्पयामास तुर्भृशं। कपिवातश्च बलवान् मेघवातश्च निःसृतः। सागरं भीमनिर्घोषं कम्पयामास तुर्भृशम्। समत्तको यष्टिभकान् पादपान् पुष्पशालिनः। उद्वहन् ऊरुवेगेन जगाम विमलेम्बरे। ऊरुवेगोद्धता वृक्ष मुहूर्तं कपिमन्वयुः। प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः। तदूरुवेगोन्मथिताः सालाश्चान्ये नगोत्तमाः। अनुजग्मुर्हनूमन्तं सैन्या इव महीपतिं। सुपुष्पिताग्रै बहुभिः पादपैरन्वितः कपिः। हनूमान् पर्वताकारो बभूवाद्भुतदर्शनः। सारवन्तोऽथ ये वृक्षा न्यमज्जन् लवणाम्भसि। भयादिव महेन्द्रस्य पर्वता वरुणालये। स नानाकुसुमैकीर्णः कपिः साङ्कुरकोरकैः। शुशुभे मेघसङ्काशः खद्योतैरिव पर्वतः। विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः। अवशीर्यन्त सलिले निवृत्ता सुहृदो यथा। लघुत्वेनोपपन्नत्तद् विचित्रं सागरे पतत्। द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं पुष्पौघेनानुविद्धेन नानावर्णेन वानरः। बभौ मेघ इवोद्यन्वै विद्युद्गणविभूषितः तस्य वेगसमाधूतैः पुष्पैस्तोयम् अदृश्यत। ताराभिरभिरामाभिः उदिताभिरिवाम्बरं तस्याम्बरगतौ बाहू ददृशाते प्रसारितौ। पर्वताग्राद्विनिष्कान्तौ पञ्चास्याविव पन्नगौ पिबन्निव बभौ श्रीमान् सोर्मिमालं महार्णवं पिपासुरिव चाकाशं ददृशे स महाकपिः। तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने सम्प्रकाशे ते पर्वतस्था विवानलौ। पिङ्गे पिङ्गाक्षमुख्यस्य बृहति परिमण्डले चक्षुषी सम्प्रकाशे ते चन्द्रसूर्या विवोदितौ। मुखं नासिकया तस्य ताम्रया ताम्रमा बभौ सन्ध्याय समभिस्पृष्टं यथा सूर्यस्य मण्डलं। लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते। अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः लाङ्गूलचक्रेण महान् शुक्लदंश्रोऽनिलात्मजः। व्यरोचत महाप्राज्ञः परिवेशीव भास्करः स्निग्धेशेनाभिताम्रेण रराजस महाकपिः। महता दारितेनेव गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तरगतो वायुः जीमूत इव गर्जति। खे यथा निपतन्त्युल्का ह्युत्तरां ताद्विनिःसृता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः। पतत्पतङ्गसङ्काशो व्यायतः शुशुभे कपिः प्रवृद्ध इव मातङ्गः कक्षया बध्यमानया। उपरिष्टाच्छरीरेण छायाया चावगाढया सागरे मारुताविष्टा नौरिवासीत्तदा कपिः। यं यं देशं समुद्रस्य जगामस महाकपिः ससतस्योरुवेगेन सोन्माद इव लक्ष्यते। सागरस्योर्मिमालानाम् उरसा शैलवर्ष्मणा अभिघ्नंस्तु महावेगः पुप्लुवे स महाकपिः। कपिवातश्च बलवान् मेघवातश्च निःसृतः सागरं भीमनिर्घोषं कम्पयामास तुर्भृशम्।